गृहे जाता यशोदा गर्भसंभवा ततस्तौ नाशयिष्यामि विन्ध्याचल निवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य मनिष्यामि वैप्रचीतांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचीतान् महासुरान् रक्तादन्ता भविष्यन्ति आडिमि कुसुमोपमः ततो मां देवता स्वर्गे मर्त्यलोके च मानवः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या मनावृष्ट्यामनम्भसे मुनिभिः संस्तुता भूमौ सम्भविष्यामि अजयोन्निजाम् तदा शतेन नेत्राणं निरीक्षिष्यामि जन्मुनि कीर्तयिष्यन्ति मनुजः शताघ्रि मिति मां ततः।